महे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सीदसादनं श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवत् श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। गेचमाय स्वाहा नारायण स्वाहा गोविंदाय नमः विष्णुवे नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संघर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अधोक्षजाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरे नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः। तिष्ठन्तु भूतपिशाचाः एते भूमिभारकाः एतेषां विरोधेन ब्रह्मकर्मसमारभे प्राणानाम्य ब्रह्मभूर्भुवस्वरम् यजमानस्योपात्त समस्तर्थक्षयद्वारा श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थं शुभे शोभने मुहूर्ते श्रीमहाविष्णोराज्ञे प्रवर्तमानस्याद्य ब्रह्मणः द्वितीयपरार्थे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायुव्यप्रदेशे कृष्णागोदावर्योः मध्यदेशे श्रीरामकृष्णापुरी विद्यापीठे समस्तदेवता ब्राह्मण हरिहर गुरुचरणसन्निधौ अस्मिन् वर्तमान व्यावहारिकदान्द्रमणिन श्री विश्वावसुनाम संवत्सरे उत्तरायणे वसंत ऋतौ वैशाखमासे कृष्णपक्षे अष्टम्यां भौमवासरे शुभनक्षत्रे शुभकरणयोगन विशेषण विशिष्टागां शुभतिथौ श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थं श्रीमान् श्रीमता कौंडिन्यसगोत्रोद्भवस्य नारायणचक्रवर्तिनामधेयस्य धर्मपत्नी ललिता नाम्नी सायकिरण्नामधे हस्तानक्षत्रजातस्य ललिता नाम्नी सायकिरण्नामधेयस्य पुष्यमी नक्षत्रजातस्य विजयदुर्गानामधेयस्य रोहिणी नक्षत्रजातस्य नागश्री विद्यानाम्नीं स्वाति नक्षत्रजातस्य साईचरणनामधेयस्य विशाखा नक्षत्रजातस्य सहकुटुम्बस्य श्रीमान् श्रीमतः भारद्वाजगोत्रोद्भवस्य शिवराङ्गट्टिनामधेयस्य चित्ता नक्षत्रजातस्य धर्मपत्न्याः आदिलक्ष्मीनाम्नीं सहकुटुम्बस्य कामेश्वरी श्वेतानाम्नीं माधण्ड्लगोत्रोद्भवस्य अनिलरेड्डिनामधेयस्य अर्चनानाम्नीं श्रीजानामधेयस्य गौरीनामधेयस्य राहुलनामधेयस्य सहकुटुम्बस्य पशुपनीलगोत्रोद्भवस्य राजरेड्डिनामधेयस्य सधर्मपत्न्याः सरितानाम्न्याः धीरजनामधेयस्य दिव्यानाम्नीं सहकुटुम्बस्य भारद्वाजगोत्रोद्भवस्य पवनकुमारनामधेयस्य सहकुटुम्बस्य हरितसगोत्रोद्भवस्य विश्वनाथजयशङ्करनामधेयस्य धर्मपत्न्याः गिरिजानाम्नीं वेङ्कटविश्वेश्वरनामधेयस्य श्री अपर्णानाम्नीं शिवशङ्करनामधेयस्य विद्यारण्यभानुविनायकनामधेयस्य शिरीषानाम्नीं वेदस्विनाम्नीं मौतिकानाम्नीं श्रीमान् श्रीमतः कौंडिन्यसगोत्रोद्भवस्य कनकादिशास्त्रिनामधेयस्य धर्मपत्न्याः सूर्यमहालक्ष्मीनाम्नीं रविशास्त्रिनामधेयस्य शुभदीपिकानाम्नीं श्रीमान् श्रीमतः श्रीवत्ससगोत्रोद्भवस्य वेङ्कटरविकिरण्नामधेयस्य सह धर्मपत्न्याः सूर्यशैलजनाम्नीं अन्नपूर्णानामधेयस्य श्रीदत्तनामधेयस्य भुवनेश्वरीनाम्नीं रविसायशिवषण्मुखनामधेयस्य सहकुटुम्बस्य श्रीमान् श्रीमतः काश्यपसगोत्रोद्भवस्य विजयरामकृष्णरावनामधेयस्य धर्मपत्न्याः उषाराणीनाम्नीं सायसुदर्शननामधेयस्य काश्यपनामधेयानाम्नीं श्रीनिकानाम्नीं सहकुटुम्बस्य
श्रीमान् श्रीमता भारद्वाजगोत्रोद्भवस्य वेङ्कटरमणरावणामधेयस्य संश्रितधर्मपत्न्या संश्रितनाम्नीं सिद्धान्तनामधेयस्य स्वामित्नाम्नीं भारद्वाजनामधेयस्य श्रीमान् श्रीमता कौण्डिन्यसगोत्रोद्भवस्य सुधाकरनामधेयस्य धर्मपत्न्याः प्रियाङ्कानाम्नीं भवज्ञानाम्नीं श्रीमान् श्रीमता वेन्नकूलगोत्रोद्भवस्य अमरेन्द्रनामधेयस्य सधर्मपत्न्याः पद्मावतीनाम्नीं सकुमारस्य प्रतिभानामधेयनाम्नीं चिट्लालगोत्रोद्भवस्य सन्तोषकुमारनामधेयस्य भावनानाम्नी सधर्मपत्न्याः भावनानाम्नीं सहकुटुम्बस्य सुभिक्षागोत्रोद्भवस्य रविचन्द्रन्नामधेयस्य सधर्मपत्न्याः गीतानाम्नीं प्रविकुमारनामधेयस्य सधर्मपत्न्याः सुनीतानाम्नीं कार्तिकेयनामधेयस्य कल्याणरावनामधेयस्य बोडागोत्रोद्भवस्य गोवर्धन्नामधेयस्य चन्दनानाम्नीं शान्वीनामधेयवत्याः सौम्यसायिनामधेयस्य सञ्जयनामधेयस्य विप्पिरिषट्लगोत्रोद्भवस्य वेणुनामधेयस्य सधर्मपत्न्याः वाणीनामधेयवत्याः श्रीवर्धन्नामधेयस्य श्रीविभानामधेयस्य कौण्डिन्यसगोत्रोद्भवस्य पाशमहेन्द्रगौडनामधेयस्य सधर्मपत्न्याः बिन्दुशिवाशगौडनामधेयवत्याः महातेजस्य नाम्नीं श्रीवृषिकेशदत्तनामधेयस्य रमावद्गोत्रोद्भवस्य लक्ष्मीहनुमन्तनामधेयस्य चरन्तेजनामधेयस्य सहकुटुम्बस्य श्रीशट्लगोत्रोद्भवस्य रमेशनामधेयस्य धर्मपत्न्याः श्रीवाणीनाम्नीं विजयलक्ष्मीनामधेयवत्याः भव्यानामधेयवत्याः सहकुटुम्बस्य शौनकसगोत्रोद्भवस्य सुब्रह्मण्यनामधेयस्य करुणानाम्नीं हरिप्रज्वलनामधेयस्य संजय श्रीपादनामधेयस्य नृसिंहमल्लगोत्रोद्भवस्य वृणालश्रीनिवासनराजनामधेयस्य सधर्मपत्न्याः सृजनानाम्नीं दुर्गानामधेयवत्याः कनीशनामधेयवत्याः हिमनिशनामधेयवत्याः काशीगोत्रोद्भवस्य विष्णुमूर्तिनामधेयस्य सधर्मपत्न्याः नागमणिनाम्नीं कुमार्याः नागलतानामधेयवत्याः शिवकुमारनामधेयस्य श्रवणीनामधेयवत्याः दीपिकानामधेयवत्याः श्रीमान् श्रीमता रामञ्जलगोत्रोद्भवस्य वेङ्कटाच्युतरामनामधेयस्य श्रीलतानाम्नीं हर्षिकानामधेयवत्याः अर्जुननामधेयस्य पगिडिपालगोत्रोद्भवस्य सतीशरेड्डिनामधेयस्य काव्यानाम्नीं नामधेयस्य सकुटुम्बस्य अद्विक्रेड्डिनामधेयस्य श्रीधरनामधेयस्य राजेश्वरीनाम्नीं शौनकसुगोत्रोद्भवस्य कनिशापा माधुरसुगोत्रोद्भवस्य रविरामकृष्णशर्मनामधेयस्य सधर्मपत्न्याः रमादेवीनाम्नीं सायकौशिकशर्मनामधेयस्य सायकीर्तननाम्नीं लोहितगोत्रोद्भवस्य चिन्तलपल्ली फणिभूषणजन्मनामधेयस्य कृष्णवेणीनाम्नीं नीललोहितनामधेयस्य कैलासनाम्नीं कपर्णीनाम्नीं सहकुटुम्बस्य भारद्वाजगोत्रोद्भवस्य रेणुकाभायनामधेयवत्याः आनन्दसिंहनामधेयस्य निहारिकानामधेयवत्याः परिमितनामधेयवत्याः वैभवनामधेयस्य सुरेन्द्रनामधेयस्य अनोत्सिंहनामधेयस्य श्रीवत्सगोत्रोद्भवस्य शशाङ्कुमारनामधेयस्य कोणुल्लगोत्रोद्भवस्य प्रकाशनामधेयस्य सहकुटुम्बस्य ग्रन्थशिलगोत्रोद्भवस्य वेङ्कटेश्वरनामधेयस्य श्रीदेवीनाम्नीं मनीषकुमारगुप्तनामधेयस्य ज्वलिताशेट्टिनाम्नीं मुदिरेट्लगोत्रोद्भवस्य नरसिंहरेड्डिनामधेयस्य सूर्यकलानाम्नीं कोण्डलरेड्डिनामधेयस्य शिवगोत्रोद्भवस्य साईबाबानामधेयस्य साईरवलिनाम्नीं
श्रीनीलगोत्रोद्भवस्य रम्यसाई नामधेयवत्याः रविकान्तनामधेयस्य वेङ्कटदेवांश नामधेयस्य चर्षित् नामधेयस्य सकुटुम्बस्य रसकुलगोत्रोद्भवस्य शरदकुमारनामधेयस्य रमादेवी नाम्नीं सकुटुम्बस्य कौशिकगोत्रोद्भवस्य नागेन्द्रशर्मनामधेयस्य दीपिकानाम्नीम् अनूह्यानाम्नीम् अनमूलनामधेयस्य मणितेजस्वरशर्मनामधेयस्य च्यवनमहर्षिगोत्रोद्भवस्य रविकुमारशर्मनामधेयस्य रविकुमारनामधेयस्य शिरीषानाम्नीं मातृमूर्तिः प्रमीलानामधेयवत्याः यजमानस्य कुमार्याः हैन्दवहिरण्यनामधेयवत्याः सकुटुम्बस्य रामाञ्जलगोत्रोद्भवस्य वेङ्कटाच्युतरामय्यनामधेयस्य शीलतानाम्नीं हर्षिकानाम्नीम् अर्जुननामधेयस्य सकुटुम्बस्य भानुमन्-ऋषिगोत्रोद्भवस्य रमेशनामधेयस्य ज्योतिनाम्नीं वेङ्कटेशनामधेयस्य झान्सीनाम्नीम् अद्वैतनामधेयस्य सकुटुम्बस्य पगिडिपालगोत्रोद्भवस्य सतीशरेड्डिनामधेयस्य काव्यारेड्डिनामधेयवत्याः अभिरामरेड्डिनामधेयस्य आद्विकरेड्डिनामधेयस्य सकुटुम्बस्य पुटदनोल्लगोत्रोद्भवस्य कृष्णारावनामधेयस्य रजतानामधेयवत्याः विनयकुमाररेड्डिनामधेयस्य विनीतकुमाररेड्डिनामधेयस्य सकुटुम्बस्य नूनिङ्गलगोत्रोद्भवस्य श्रीनिवासुलनामधेयस्य शेषम्मनामधेयवत्याः वेङ्कटवेदांशनामधेयस्य कौशिकगोत्रोद्भवस्य रामारावनामधेयस्य सरस्वतीनामधेयवत्याः सकुटुम्बस्य पानुपुनाल्लगोत्रोद्भवस्य ललिताप्रसादरावनामधेयस्य गोविन्दकुमारीनाम्नीं कृष्णचैतन्यनामधेयस्य इन्दुमाधवीनाम्नीम् अद्वैतनामधेयस्य विष्णुवर्धनरावनामधेयस्य प्रत्युषानामधेयवत्याः आश्रितानामधेयवत्याः महतीनामधेयवत्याः सितारानामधेयवत्याः सकुटुम्बस्य काश्यपसुगोत्रोद्भवस्य शरद्राजनामधेयस्य वेङ्कटनारायणराजनामधेयस्य सोनियाराजनामधेयस्य वेदादित्यनामधेयस्य नित्यानाम्नीं सकुटुम्बस्य कौमुन्दलगोत्रोद्भवस्य शिवप्रसादनामधेयस्य नागरत्नं नामधेयस्य प्रह्लादनामधेयस्य सकुटुम्बस्य कौण्डिन्यसगोत्रोद्भवस्य रविनामधेयस्य सुनीतानामधेयवत्याः भव्यदेदनामधेयस्य शाण्डिल्यसगोत्रोद्भवस्य रामप्रसादनामधेयस्य मञ्जुलराणीनामधेयवत्याः लक्ष्मीनरसिंहमूर्तिनामधेयस्य सकुटुम्बस्य कास्यकसगोत्रोद्भवस्य कृष्णराघवेन्द्र नामधेयस्य शिरीषानाम्नीम् आनन्दनामधेयस्य कोणोल्लगोत्रोद्भवस्य भास्कररेड्डिनामधेयस्य ज्योत्स्नानामधेयवत्याः दर्शिकानामधेयवत्याः सकुटुम्बस्य मुलकुलगोत्रोद्भवस्य मल्लिकार्जुननामधेयस्य राजकलानामधेयवत्याः दीपिकानामधेयवत्याः पशुनुल्लगोत्रोद्भवस्य श्रीनिवासनामधेयस्य आर्द्रानक्षत्रजातस्य सधर्मपत्न्याः मानसानामधेयवत्याः मखानक्षत्रजातस्य भुविक्नामधेयस्य पूर्वाषाढनक्षत्रजातस्य सकुटुम्बस्य भार्गवसगोत्रोद्भवस्य सरोजिनीनामधेयवत्याः सकुमार्याः कृष्णचैतन्यनामधेयस्य रजनीकृष्णनामधेयस्य प्रियङ्कानामधेयवत्याः मैथिलीनामधेयवत्याः मीनाक्षीनामधेयवत्याः तेजस्वीनामधेयवत्याः सकुटुम्बस्य पेण्डुकुलगोत्रोद्भवस्य मालचन्द्रमौलिगुप्तनामधेयस्य रविन्द्रकुमारनामधेयस्य राधिकानाम्नीं
अपूर्वहरिजनीनामधेयस्य गणेशहरिचन्द्रनामधेयस्य किशोरकुमारनामधेयस्य लक्ष्मीदेविकानामधेयवत्याः गुरुशरण्नामधेयस्य दीपिकुमारनामधेयस्य राधिकानामधेयवत्याः सिद्धान्तचन्द्रसमेतनामधेयस्य भारद्वाजगोत्रोद्भवस्य चन्द्रमौलिनामधेयस्य धर्मपत्नी श्रीवाणीनामधेयवत्याः मल्लिकानामधेयवत्याः साईविश्वनाथनामधेयस्य दावाल्यनामधेयवत्याः निधिरानामधेयवत्याः साईतरणीनामधेयत्याः मोहन्नामधेयस्य सहकुटुम्बस्य तावसपालगोत्रोद्भवस्य सत्यविश्वेश्वररेड्डिनामधेयस्य वसुधा सधर्मपत्न्याः वसुधानाम्नीं उमानस्य रामकृष्णरेड्डिनामधेयस्य सहकुटुम्बस्य पैडिपालगोत्रोद्भवस्य रमेशनामधेयस्य चित्तानक्षत्रजातस्य सधर्मपत्न्याः नागमणिनाम्नी मनोराजनक्षत्रजातस्य सकुमारस्य रैवन्तनामधेयस्य स्वातिनक्षत्रजातस्य प्रतीकनामधेयस्य अश्विनीनक्षत्रजातस्य सहकुटुम्बस्य पकडिपालगोत्रोद्भवस्य सुरेन्द्ररेड्डिनामधेयस्य सधर्मपत्न्याः पद्मनामधेयवत्याः दिलीपरेड्डिनामधेयस्य निखिलनामधेयवत्याः नीरवनामधेयस्य सहकुटुम्बस्य काश्यपसगोत्रोद्भवस्य कृष्णानन्दरावनामधेयस्य सधर्मपत्न्याः वेङ्कटनागलक्ष्मीनामधेयस्य वेङ्कटनागपुष्करनामधेयस्य निखिलनामधेयस्य यालकुलगोत्रोद्भवस्य सुमनरेड्डिनामधेयस्य लावण्यानामधेयवत्याः अभिषिक्तनामधेयस्य कार्तिकेयनामधेयस्य ऋषिकानामधेयवत्याः सत्यरेड्डिनामधेयस्य अण्डमनामधेयवत्याः श्रीवत्सगोत्रोद्भवस्य सुरेन्द्रनाथनामधेयस्य धर्मपत्न्याः पद्मजानामधेयवत्याः सहकुटुम्बस्य सदृष्टिगोत्रोद्भवस्य वेङ्कटेशनामधेयस्य चन्द्रकलानामधेयवत्याः राजेशनामधेयस्य सुरेशनामधेयस्य राकेशनामधेयस्य सहकुटुम्बस्य वयनोल्लगोत्रोद्भवस्य वेङ्कटराजारेड्डिनामधेयस्य सहकुटुम्बस्य मार्कण्डेयगोत्रोद्भवस्य सुधाकरनामधेयस्य धर्मपत्न्याः चन्द्रकलानामधेयवत्याः कौण्डिन्यसगोत्रोद्भवस्य वेङ्कटेशनामधेयस्य संगीतानामधेयवत्याः कौण्डिन्यसगोत्रोद्भवस्य यशवन्तनामधेयस्य धर्मपत्न्याः सिन्धुजानामधेयवत्याः श्रीयांशनामधेयस्य कार्तिकेयनामधेयस्य सहकुटुम्बस्य जिल्लगोत्रोद्भवस्य रमेशनामधेयस्य धर्मपत्न्याः इन्दिरानामधेयवत्याः तनुष्नामधेयस्य विष्णुवर्षितनामधेयस्य सहकुटुम्बस्य पैडिपालगोत्रोद्भवस्य मुरळीनामधेयस्य धर्मपत्न्याः स्वातिनामधेयवत्याः जाह्नवीनामधेयवत्याः हयग्रीवनामधेयस्य सहकुटुम्बस्य पुल्लिकालगोत्रोद्भवस्य अंकमचौधरीनामधेयवत्याः वेङ्कटशिरीशनामधेयवत्याः प्रज्ञयसायिश्रीनामधेयवत्याः श्रीनन्दीशनामधेयस्य सहकुटुम्बस्य पमिडिपालगोत्रोद्भवस्य अन्नपूर्णमनामधेयस्य साम्राज्यनामधेयवत्याः सहकुटुम्बस्य शिलकोटिगोत्रोद्भवस्य शिवाजी मल्लदिनामधेयस्य सधर्मपत्न्याः मञ्जूषनामधेयवत्याः अर्जुननामधेयस्य इफानामधेयवत्याः सहकुटुम्बस्य भारद्वाजगोत्रोद्भवस्य कमलानामधेयवत्याः वेङ्कटरमणमूर्तिनामधेयस्य रामचन्द्रमूर्तिनामधेयस्य सहकुटुम्बस्य कौण्डिन्यसगोत्रोद्भवस्य श्रीनिवासनामधेयस्य विजयभार्गवीनामधेयवत्याः विजयभाग्यनामधेयवत्याः सहकुटुम्बस्य भारद्वाजगोत्रोद्भवस्य पालकुर्ति वेङ्कटेश्वररावनामधेयस्य धर्मपत्न्याः सुजातानामधेयवत्याः नवीनकुमारनामधेयस्य अनितानामधेयवत्याः साईसङ्कीर्तिनामधेयस्य सहकुटुम्बस्य लोहितसगोत्रोद्भवस्य शर्मनामधेयस्य मञ्जुलानामधेयवत्याः सहकुटुम्बस्य गोत्रोद्भवस्य पुरुषोत्तमरेड्डिनामधेयस्य सधर्मपत्न्याः सुकन्यानामधेयवत्याः
अश्विनीनामधेयवत्याः दीपिकानामधेयवत्याः अनेकानामधेयवत्याः सहकुटुम्बस्य पलकपालगोत्रोद्भवस्य सुधाकररेड्डिनामधेयस्य रविन्द्रनामधेयवत्याः अर्जुननामधेयस्य सौम्यनामधेयवत्याः निशान्तनामधेयस्य हरितसगोत्रोद्भवस्य लीलावतीनामधेयस्य श्रीमन्नामधेयस्य लीलावतीनामधेयवत्याः श्रीमन्नामधेयस्य श्रीजानामधेयवत्याः सहकुटुम्बस्य पाण्डवलगोत्रोद्भवस्य जङ्गय्यनामधेयस्य धर्मज्ञः रेणुकानामधेयवत्याः राजोनामधेयस्य अनुषानामधेयवत्याः शरत्कुमारनामधेयस्य सहकुटुम्बस्य मौद्गल्वसगोत्रोद्भवस्य विजयलक्ष्मीनामधेयवत्याः वेङ्कटसुब्बाराव नामधेयस्य श्रीलक्ष्मीप्रसन्नामधेयवत्याः अशोककुमारनामधेयस्य वाणीकुमारीनामधेयवत्याः वेङ्कटनरसिंहसुप्रीतनामधेयस्य शिवनागसुजीतनामधेयस्य सहकुटुम्बस्य कौण्डिन्यसगोत्रोद्भवस्य उम्मेन्तलशेषगिरिरावनामधेयस्य पद्मलतानामधेयवत्याः हरिवरुणनामधेयस्य हृजीकेशनामधेयस्य सहकुटुम्बस्य श्रीवत्सगोत्रोद्भवस्य वेङ्कटसुब्रह्मण्यरघुकिरण्नामधेयस्य धर्मपत्न्याः सूर्यशैलेजान् अन्नपूर्णानामधेयवत्याः आर्द्रनक्षत्रजातस्य सहकुटुम्बस्य पाण्डवलगोत्रोद्भवस्य शिवनामधेयस्य सहधर्मपत्न्याः नामधेयवत्याः सहकुमारस्य नन्दीश अञ्जयनामधेयस्य महांशनामधेयस्य सहकुटुम्बस्य रायलकुलगोत्रोद्भवस्य रघुकुमारनामधेयस्य धर्मपत्न्याः मानसानामधेयवत्याः इरुगोल्लगोत्रोद्भवस्य पोरुरेड्डिनामधेयस्य साहित्यरेड्डिनामधेयवत्याः अंजनरेड्डिनामधेयस्य स्वर्णलतानामधेयवत्याः पुदुनोल्लगोत्रोद्भवस्य इन्द्रारेड्डिनामधेयवत्याः पूर्वाषाढनक्षत्रजातस्य प्रशान्तिनामधेयवत्याः अनुराधानक्षत्रजातस्य साई नरसिंहारेड्डिनामधेयस्य मृगशिरनक्षत्रजातस्य कमलकान्तरेड्डिनामधेयस्य मृगशिरनक्षत्रजातस्य सहकुटुम्बस्य आरुणोल्लगोत्रोद्भवस्य जयपालरेड्डिनामधेयस्य श्रुतीनामधेयवत्याः श्रीमन्वैष्णवरेड्डिनामधेयस्य परवन्तरेड्डिनामधेयस्य पुष्पम्मनामधेयवत्याः दारुकाऋषिगोत्रोद्भवस्य धनलक्ष्मीनामधेयवत्याः दिव्यानामधेयवत्याः सहकुटुम्बस्य कनवरसगोत्रोद्भवस्य गोपालकृष्णनामधेयस्य लक्ष्मीनामधेयवत्याः मधुसूदन नामधेयवत्याः सहकुटुम्बस्य मुनुमनोल्लगोत्रोद्भवस्य अनिलरेड्डिनामधेयस्य भास्कररेड्डिनामधेयस्य पद्मजानामधेयवत्याः शैलङ्कायनसगोत्रोद्भवस्य भास्वराज्श्याम सुन्दरनामधेयस्य कृष्णकुमारीनामधेयवत्याः सहकुटुम्बस्य मञ्जुनोल्लगोत्रोद्भवस्य अरविन्दरेड्डिनामधेयस्य धर्मपत्न्याः सौजन्यनामधेयवत्याः आदित्यरेड्डिनामधेयस्य प्रणवरेड्डिनामधेयस्य यजमानस्य मातुः विजयम्मनामधेयवत्याः सहकुटुम्बस्य क्षेमस्थैर्यधैर्यवीर्यविजयाभयायुरारोग्य ऐनोल्लगोत्रोद्भवस्य वरिकुण्ठ नागपरशुरामनामधेयस्य धर्मपत्न्याः श्रीलानामधेयवत्याः ललितानामधेयवत्याः भावेशनामधेयस्य गोत्रोद्भवस्य शेषशायिभारतीनामधेयस्य उत्तराभाद्रनक्षत्र चतुर्थचरणजातस्य सहकुटुम्बस्य क्षेमस्थैर्यधैर्य वीर्यविजयाभयायुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षचतुर्विधफलपुरुषार्थसिद्ध्यर्थकलशाराधनं करिष्ये। कलशस्योपरि हस्तं निधागा कलशस्य मुखे विष्णुः कण्ठे रुद्रस्समाश्रितः मूले तत्र स्थितो ब्रह्म मध्यमा त्रिगुणाः स्मृताः कक्षौ च सागराः सर्वे
सप्तद्वीपावसुन्धरा ऋग्वेदोऽधर्वेदः सामवेदोह्यधर्वणः अङ्गैष्टवेदाः सर्वे कलजाम्बुधमाश्रिताः ओमाकलशे एषु धावति पवित्रे परिशिच्यते उक्थैर्यज्ञेश वर्धते आपो वायदगो सर्वं विश्वाभूतान्यापः प्राणावापः पशवापोन्नमापो मृतमापः सम्राडापो विराडापः स्वराडापश्छन्दागस्यापो ज्योति गुष्यापो यजो गुष्यापः सत्यमापः सर्वा देवता आपो भूर्भुवस्वरापो गंगे जमुने कृष्णे गोदावरी सरस्वती नर्मदे सिन्धु कावेर्यो जलेऽस्मिन् सन्निधिं कुरु कावेरी तुंगभद्रा च कृष्णवेणी च गौतमी भागीरथी च विक्राताः पंचगंगाः प्रकीर्तिताः पूजार्थं दुर्दक्षेकारकाः कलशोदकेन पूजाद्रव्याणि सम्प्रोक्ष्य देवं सम्प्रोक्ष्य आत्मानं च सम्प्रोक्ष्य प्रभः निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा श्रीमहागणाधिपतये नमः ध्यायामि अर्धनपूर्वकनमस्कारान् समर्पयामि मुच्चरन्तमनुमते मृळयानस्वस्ति अमृतं वै प्राणामृतमापः प्राणानेव यथा स्ते विश्वतः सोमवृष्णियं भवावाजस्य दङ्गधे क्षीरेण स्नपयामि दुधिक्रावण्णाकारिषञ्जिष्णारश्वस्य वाजिनः सुरभिनमुखाकरत्प्रण आयोगोषिदारिषत् दध्ना स्नपयामि शुक्रमसि ज्योतिरसि तेजोसि देवो वत्सवितोत्पन्ना त्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः आद्येन स्नपयामि मधुवातारुदागते मधुक्षरन्ति सिन्धवः माध्वीर्नस्सन्तोषधीः मधुनक्तमुतोषति मधुमत्पार्थिवकोरदः मधुद्यौरस्तनः पिता मधुमान्नो वनस्पतिर्मधुमागो अस्तु सूर्यः माध्वीर्गावो भवन्तु नः मधुना स्नपयामि स्वादुः पवस्व दिव्याय जन्मने स्वादुरिन्द्राय सुहवीतु नाम्ने स्वादुर्मित्रागवर्णागवागवे बृहस्पतये मधुमाङ्गदाभ्यः शर्करेण स्नपयामि या फलाय पुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्द्रमोहसः फलोदकेन स्नपयामि च मे प्रियंच मे नु कामश्च मे कामश्च मे सौमनसश्च मे भद्रंच मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे सीरञ्च मे लगश्च मार्तञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामगच्छ मे जीवातुश्च मे दीर्घागित्वञ्च मे नमित्रञ्च मे भगञ्च मे सुगञ्च मे शयनञ्च मे सूचा च मे सुदिनञ्च मे ओम नमो भगवते रुद्राय यथा नः सर्वमिज्जगदयक्ष्मगो सुमनासत् अध्यभूतदधिवत्का प्रथमो दैव्योऽभिषक अहेगश्च सर्वान् जम्भगन् सर्वाश्चगातु धान्यः असो यस्ताम्रो अरुणौ तपभ्रुस्सु मङ्गलः एचेमागो रुद्राभितो दिक्षश्रिता सहस्रजो वैशाखो हेडैमहे असव्यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुतः ऋगः तैनं विश्वाभूतानि सदृष्टवे उभाभ्यां तते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्त विश्वतः अथो यैषुतिस्तवारे अस्मन्निधे हिदं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्रा नमो हिरण्यबाहवे सेनान्ये दिशां च पतगे नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतगे नमो नमः सस्पिञ्जरागत्पिशीमते पथीनां पतगे नमो नमो बभ्युषाय विव्याधिनेन्नानां पतगे नमो नमो हरिकेशायोपवीतिने पुष्टानां पतगे नमो नमो भवस्य हेत्यै जगतां पतगे नमो नमो रुद्राय तथा विनेक्षेत्राणां पतगे नमो नमः सूताय हन्त्याय वनानां पतगे नमो नमो रोहिताय स्थपतगे वृक्षाणां पतगे नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतगे नमो नमो भवन्तगे वारिवस्कृताय औषधीनां पतगे नमो नमो उच्चैर्घोषाय क्रन्दगते पत्तीनां पतगे नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतगे नमः नमः सहमानाय निव्याधिना व्याधिनीनां पतगे नमो नमः ककुभाग निषङ्गिने स्तेनानां पतगे नमो नमो निषङ्गिनैषुधिमते तस्कराणां पतगे नमो नमो वञ्चते परिवञ्चते स्थागूनां पतगे नमो नमो निचेदवे परिचरायारण्यानां पतगे नमो नमः सृकाविभ्यो निर्भरमोसभ्यो मुष्णतां पतगे नमो नमो सिमभ्यो नक्तञ्जलभ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः
नमः व्याधिनेभ्यो विविध्यन्तीभ्यश्च वो नमो नमो गणाभ्यस्त्रिगोहदिभ्यश्च वो नमो नमो गुरुत्सेभ्यो गुरुत्सपदिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपदिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यः रथपतिभ्यश्च वो नमो नमः श्रियागत प्रथमागत नमः आशवेताजिरागत नमः शीघ्रियागत शीभ्यागत नमः ऊर्म्यागत वत्सन्यागत नमः स्रोतस्यागत द्वीप्यागत नमो ज्येष्ठागत कनिष्ठागत नमः पूर्वदागत अपरदागत नमो मध्यमागत अपकल्पागत तप्यागत नमो वात्यागत रेश्म्यागत नमो वास्तव्यागत वास्तुपागत नमः हर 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 नमः सोमागत रुद्रागत नमस्ताम्रागत अरुणागत नमः शैलागत पशुपतगेत नमः उग्रागत भीमागत नमो अग्रे वधागत दूरे वधागत नमो हन्त्रेत हनीयसेत नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराग नमः शम्भवे तमगो भवेत नमः शङ्करागत मयस्करागत नमः शिवागत शिवतरागत नमस्तीर्थ्यागत कूल्यागत नमः पार्यागत पार्यागत नमः प्रतरनागतोत्तरनागत नमः तार्यागत लाद्यागत नमः षष्प्यागत फेन् बोर करतो ना